विलसित मंजुळ मंजूषा सुंदर सुरभाषा मुनिवर विकसित कविवर विलसित मंजुळ मंजूषा सुंदर सुरभाषा ऐमादस्तव पोषण चमदा मम वचना गीता सुंदर सुरभाषा मुनिवर विकसित कविवर विलसित मंजुळ मंजूषा सुंदर सुरभाषा गतिमति प्रेरक काव्य विशारदे तव संप्रतिरेषा सुंदर सुरभाषा मुनिवर विकसित कविवर विलसित मंजुळ मंजूषा सुंदर सुरभाषा वेदांत विचार वैद्य व्योम शास्त्रादि विहार विजयते धराया सुंदर सुरभाषा मुनिवर विकसित कविवर विलसित मंजुळ मंजूषा सुंदर सुरभाषा सुंदर सुरभाषा सुंदर सुरभाषा कविवर विलसित मंजुळ मंजूषा सुंदर सुरभाषा मुनिवर विकसित कविवर विलसित मंजुळ मंजूषा सुंदर सुरभाषा ऐमादस्तव पोषण चमदा मम वचना गीता सुंदर सुरभाषा मुनिवर स्वागतम. आषाढ मासः पंढरपूर वारी चातुर्मासः तथा आह्लाददायकः पर्जन्य वर्षावः इत्यादिभिः विशिष्यते. किन्तु आषाढस्य प्रथमदिने केवल एकमेव नाम मनसि विराजते, कालिदासः. तस्य एव अधिकारः अस्ति अस्मिन् दिने. अद्य आषाढस्य प्रथमदिनः. आदरणीयाः मान्यवराः, संस्कृतप्रेमिणः च वयं सर्वे
कालिदासदिनस्य आचरणं कर्तुं सम्मिलिताः। अहं शिरीष अत्रे, ठाणे विद्वत् परिषत् प्रमुखा अस्मिन् सायंकाले भवतां सर्वेषां हार्दं स्वागतं करोमि। वयं भाग्यवन्तः यत् कार्यक्रमस्य अतिथिपदं मान्या प्राध्यापिका मेधा सोमन् भगिनी स्वीकृतवती। कार्यक्रमस्य आरम्भं कर्तुम् अहं ठाणे जनपदमन्त्रिणीं दीप्ति भगिनीं निवेदयामि। धन्यवादः। आरम्भं वयं भारतमातुः पूजनेन कुर्मः। प्रथमं दीपप्रज्वलनं कुर्मः। पार्पणम्। रत्नाकरधौतपदा हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरम्, वन्दे भारतमातरम्। कालिदासदिननिमित्तम् एषः कार्यक्रमः, अतः कालिदासस्य पूजनमपि कुर्मः। कालिदासस्य प्रतिमामपि सद्यस्कमाध्यमेन एव मालार्पणं तथा पुष्पार्पणं कुर्मः। कालिदासाय नमः। इदानीं प्रथमं वयं ध्येयमन्त्रं गायामः। सर्वे म्यूट् मध्ये एव गायन्तु। अहं साक्षात् अत्र स्क्रीन् उपरि दर्शयामि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्, संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये, वन्दे संस्कृतमातरम्, वन्दे संस्कृतमातरम्। अद्य आषाढस्य प्रथमः दिनः। तर्हि अद्य अस्माकं ठाणे जनपदतः नाम प्रतिवर्षं वयं कालिदासदिनस्य आचरणं कुर्मः। अस्मिन् वर्षे अपि अस्माभिः सर्वैः मिलित्वा, यथा वर्षाकालः अस्ति यथा प्रत्यक्षं तु न शक्यं, पुनः तथा व्याप्ति अपि भवतु एतस्य कार्यक्रमस्य इत्यर्थं सद्यस्कमाध्यमेन एतस्य कार्यक्रमस्य योजनं कृतमस्ति। सर्वे कार्यकर्तारः बहु उत्साहेन अत्र सहभागं स्वीकुर्वन्ति इति सूचितवन्तः। ते अत्र आगत्य प्रदर्शनानि कुर्वन्ति विविधानि। कालिदासस्य विषये आदरं प्रकटयितुं तेषां मनसि ये भावाः सन्ति ते अत्र आगत्य वदिष्यन्ति, विविधानि प्रदर्शनानि अपि करिष्यन्ति। तर्हि सर्वेषां स्वागतम्। अत्र अस्माकं विद्वत् परिषत् प्रमुखा शिरीष अत्रे भगिनी अस्ति, तथा च प्रान्तस्य विद्वत् परिषत् प्रमुखः महाबल भट्ट महोदय अपि अस्ति। महोदयस्य स्वागतं करोमि। अतिथि महोदया अस्ति, तस्यै अपि नमः। तर्हि कृपया इतः परं कार्यक्रमम् अग्रे नयतु इति शिरीष भगिन्यै निवेदयामि। कृपया स्वीकरोतु भगिनी। धन्यवादः दीप्ति भगिनी। इदानीं प्रतिभा पाटणकर भगिनी कालिदासस्य साहित्यविषये प्रस्तुतिं करोति। प्रतिभा भगिनी। कालिदासदिनम् अस्ति। महाकवि कालिदासविषये अहं किञ्चित् वक्तुमिच्छामि। कविकुलगुरुः, कविशिरोमणि, कविश्रेष्ठः इत्यादयः उपाधयः कालिदासस्य विषये प्रसिद्धाः। कालिदासस्य जन्मस्थानं काश्मीरः वा उज्जयिनी इति निश्चितं वक्तुं न शक्यते। न च तस्य महानुभावस्य जीवनकालविषये कश्चित् निर्णयः अस्ति। महाराज विक्रमादित्यस्य राजसभायाः अयं प्रतिष्ठितो विद्वानः इति सर्वैः स्वीक्रियते। महाकवेः कालिदासस्य प्राधान्येन 7 रचनाः सन्ति। रचनानां नामानि कुमारसम्भव महाकाव्यं, रघुवंश महाकाव्यं च 2 महाकाव्ये, ऋतुसंहारः, मेघदूतै च 2 खण्डकाव्ये।
अभिज्ञानशाकुन्तलं, मालविकाग्निमित्रं, विक्रमवर्षीयं च त्रीणि नाटकानि। महाकवि कालिदासः न केवलं भारतस्य किन्तु विश्वस्य श्रेष्ठः कविः अस्ति। केनचित् कविना उक्तं, पुरा कविना गणना प्रसंगे कनिष्ठिकाधिष्ठित कालिदासः अद्यापि तत्तुल्य कवेरभावात् अनामिका सार्थवती बभूव। पुरा एकदा सर्वे विद्वांसाः पंडिताः च कवीनां गणनां कुर्मः इति विचिन्त्य उपविशन्ति। प्रथमः कवि कालिदासः इति गणना कर्तुम् आरब्धवन्तः। कनिष्ठिका अधिष्ठित कालिदासः इत्युक्ते कनिष्ठिकायाः नाम कालिदास इति स्थापितवन्तः। तदनन्तरं समीपे स्थिताम् अङ्गुलिं निर्देश्य अस्य नाम किम्, अत्र कः कविः भवेत् इति विचिन्त्य किमपि नाम न स्फुरितं तेषां मनसि। इत्युक्ते गणनाम् एव त्यक्तवन्तः। कालिदासः सदृशः अन्य कोऽपि कविः नास्ति। कवेः अभावात् अस्य नाम अनामिका। इयं तु कालिदासः अधिष्ठिता, इयं तु नाम नास्ति। कालिदासस्य तुल्यं कोऽपि कविः नासीत्। तस्मात् कारणात् अनामिकायाः नाम योग्यम् एव। कवि कालिदासेन विरचिताः 7 ग्रन्थाः अतीव प्रसिद्धाः सन्ति। उपमा कालिदासस्य इति उक्ति तस्य विषये सुप्रसिद्धा अस्ति। कालिदासः संस्कृतसाहित्ये लोकोत्तरः कविः अस्ति। तस्य काव्ये क्लिष्टता कृत्रिमता च किञ्चित् मात्रम् अपि नास्ति। महाकवि कालिदासस्य प्रतिभा सर्वतोमुखी अस्ति। महाकवि कालिदासाय नमस्कृत्यम् अहं विरमामि। धन्यवादः। यत् प्राचीन काले संस्कृत भाषा जनपद भाषा आसीत्, तस्य प्रमाणम् अस्ति एषा कथा। एकदा कालिदासः एकं ग्रामं गतवान्। तत्र सः एकां बालिकां दृष्टवान्। बालिका किमपि लिखन्ती आसीत्। कः संवादः अभवत् तदा? कालिदास पृच्छति, का त्वं बाले? काञ्चनमाला। कस्या पुत्री? कनकलतायाः। हस्ते किं ते? तालिपत्रम्। का वा रेखा? क ख ग घ। तर्हि अस्ति खलु प्राचीनकाले संस्कृत भाषा जनपद भाषा। धन्यवादः। नमो नमः। कालिदासस्य सूक्तिषु प्रीतिर्मधुरसान्दासु मञ्जरीष्विव जायते। बाणभट्टस्य हर्षचरिततः एषः श्लोकः अस्ति। अर्थः अस्ति, कालिदासस्य आम्रमञ्जरी इव मधुरः सुरसः च सूक्तयः कस्य हृदि प्रेमभावस्य निर्माणं न करोति। राजशेखरः। एकोऽपि न जीयते हन्त कालिदासो केनचित् कालिदासत्रयी किमु। श्लोकः अस्ति राजशेखरस्य काव्यमीमांसा इति ग्रन्थतः। तथैव जल्लणस्य सूक्तिमुक्तावलीतः तथा हरिकवेः सुभाषितावलीतः कालिदासत्रयी आसीत् इति कथ्यते। एषः तु संशोधनस्य विषयः। किन्तु यदि वयं केवलम् अर्थानुसारं जानीमः तर्हि
कविः कथयति यत् शृङ्गाररसस्य अभिव्यक्त्यां कालिदासः अद्वितीयः आसीत्। घटीभूतमभूत् पूर्वमथवा स्वर्लोकभूलोकयो रैश्वर्यं यदि वाञ्छसि प्रियसखे शाकुन्तलं सेव्यताम्। प्रियमित्र, यदि भवान् वसंत ऋतोः समस्त पुष्पफलैः तथा ग्रीष्मकालस्य पुष्पफलैः च संतृप्तं मोहितं चित्तम् अथवा स्वर्गलोकस्य तथा भूलोकस्य ऐश्वर्यम् एकत्रम् अनुभवितुम् इच्छति तर्हि शाकुन्तलस्य अनुभूतिं प्राप्नोतु। धन्यवादः। संस्कृतव्याकरणपरम्परायां महाकवेः कालिदासस्य अत्यन्तिकं महत्त्वं वर्तते। विक्रमादित्यस्य नवरत्नेषु अन्यतमः एषः आशुरचनायां प्रसिद्धः। रघुवंशं कुमार इति द्वे महाकाव्ये एकं कथाम् इदानीम् अहं श्रावयामि। कालिदासः कथं झटिति आशु सः कविता रचयति इति। एकदा किम् अभवत्, राजा विक्रमादित्यः अपृच्छत् यत् 10 चञ्चलवस्तूनां नामानि वदतु। नाम केवलं 10 चञ्चलवस्तूनः न, तर्हि तेषाम् आद्याक्षरं मकारः भवतु इति अपि सः वदत् राजा। यावत् अन्ये सर्वे चिन्तयन् आसन् तावत् कालिदासः झटिति अवदत् मा मनो मधुपो मेघो मर्कटो मद्यपो मरुत् मक्षिका मत्पुणो मत्स्यो मकाराः 10 चञ्चलाः। अधुना एतस्य श्लोकस्य विषये किञ्चित् विवरणं करोमि। मा नाम लक्ष्मीः। वयं सर्वे जानीमः लक्ष्मी तु चञ्चला एव। यदि अहं किमपि 100 रूप्यकाणां धनपत्रं दत्वा वस्तुं क्रीणामि, शाकं क्रीणामि, तर्हि मम समीपे यत् धनपत्रम् अस्ति तत् धनपत्रं शाकविक्रेतुः समीपं गच्छति। पुनः सः अग्रे यदि किमपि तेन धनपत्रेण किमपि क्रीणाति तर्हि तद् धनपत्रम् अन्यस्य कस्यापि समीपं गच्छति। एवमेवं लक्ष्मीः चञ्चलः वर्तते। अग्रे अस्ति मनः। पश्यतु, इदानीं वयं सर्वे अत्र गृहे स्मः। अहं यदि वदामि हिमालये कश्चन मुनिः पद्मासने उपविश्य तपः आचरन् अस्ति इति, तर्हि वयं सर्वे मनसा हिमालयं गतवन्तः किल? वयं सर्वे गृहे स्मः, परन्तु मनसा वयं हिमालयं गत्वा तत्र कश्चन मुनिः पद्मासने उपविश्य तस्य दर्शनमपि वयं कृतवन्तः। पुनः भगवद्गीतायामपि अर्जुनः वदति यत् चञ्चलं हि मनः कृष्ण प्रमाथि बलवद्दृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करः सः पुष्पात् पुष्पं भ्रमति अटनं करोति सोऽपि चञ्चलः। अग्रे अस्ति मेघः। सम्प्रति वर्षाकालः, आकाशे मेघानाम् इतस्ततः सञ्चारं वयं द्रष्टुं शक्नुमः। कालिदासेन तु शापितस्य यक्षस्य कथायाः आधारेण मेघदूतस्य रचना कृता अस्ति। किमर्थं? यतोहि मेघः चञ्चलः, सः इतस्ततः भ्रमणं कर्तुं शक्नोति इति। अस्मिन् कथायां यक्षः स्वप्रेयसीं प्रति मेघद्वारा सन्देशं प्रेषयति। अग्रे अस्ति मद्यपः। मद्यपि विषये अधिकं कथनं न आवश्यकम् अत्र। नाम सुरापानात् परं सः कथं चलति इति वयं सर्वे जानीमः। अग्रे अस्ति मर्कटः। वृक्षात् वृक्षं कूर्दमानं मर्कटं वयं सर्वे बहुवारं दृष्टवन्तः। किञ्चिदपि क्षणमपि सः एकस्मिन् स्थाने कदापि न तिष्ठति। अग्रे अस्ति सप्तमं मरुत। यद्यपि साक्षात् न दृश्यते तथापि एतस्य सञ्चारः सर्वत्र वर्तते। वयं तस्य अनुभवं कर्तुं शक्नुमः। अष्टमः अस्ति मक्षिका। मिष्टापणं भवतु वा गृहं भवतु वा अन्यत्र सर्वत्र वयं पश्यामः एषा मक्षिका एकस्मिन् स्थाने कदापि न तिष्ठति, सा इतस्ततः उड्डयति। नवमः अस्ति मत्कुणः। प्रायः सम्प्रति मत्कुणाः न दृश्यन्ते, परन्तु पुरा एतेषां सञ्चारः सर्वत्र अस्ति। आतल्पं स्वसाम्राज्यं मत्वा एषः रक्तपिपासुः खट्वायां सर्वत्र भ्रमणं करोति स्म। अन्तिमः अस्ति मत्स्यः। जलवासिनः मत्स्यः तडागेषु, नदीषु, समुद्रेषु वा सर्वत्र तरणं करोति।
अतः मत्स्यः अपि चञ्चलः। नाम कालिदासः झटिति 10 चञ्चलवस्तूनां नामानि उक्तवान्। पुनः नाम सर्वेषाम् आद्याक्षरं मकारः अस्ति। मकारः यथा मा लक्ष्मीः, मनः, मधुपः, मेघः, मर्कटः, मद्यपः, मरुत्, मक्षिका, मत्पुण, मत्स्य एवं मकार 10 चञ्चलः। एतेन कालिदासस्य महतीम् अस्माभिः ज्ञायते। अतः एव सर्वे वदन्ति पुरा कवीनां गणना प्रसंगे कनिष्ठिकाधिष्ठित कालिदासः अद्यापि तत्तुल्य कवेरभवात् अनामिका सार्थवती बभूव। धन्यवादः। बहु समीचीनं, धन्यवादः। कथायाः शीर्षकः अस्ति बाधति इति बाधते। कालिदासः एकदा रात्रौ छद्मवेषं धृत्वा नगरे अटन् आसीत्। परेद्युः प्रातःकाले भोजराजस्य अपि कुत्रापि गन्तव्यमासीत्। राज्ञः शिबिकां वोढुं वाहकाः अपर्याप्ता इत्यतः राजभटाः नगरवीथीषु अटन्तं छद्मवेषधारिणं कालिदासं शिबिकां वोढुं नियुक्तवन्तः। एतादृशे कर्मसु कालिदासस्य अभ्यासः न आसीत् इत्यतः सः अचिरात् एव श्रान्तः अभवत्। श्रान्तं कालिदासं वीक्ष्य कारुणिकः भोजराजः अपृच्छत्, अयम् आन्दोलिकादण्डः तव बाधति वा न वा इति। कालिदासः प्रत्यवदत्, न अयम् आन्दोलिकादण्डः तव बाधति बाधते इति। तच्छ्रुत्वा एषः शिबिकावाहकः न सामान्यः कोऽपि, परन्तु मम प्रेष्ठः कालिदास एव इति ज्ञात्वा भोजराजः कालिदासं शिबिकायाम् आसनं प्रदत्तवान्। भोजराजेन प्रयुक्तः बाधति शब्दः सदोषः आसीत् इति सुव्यक्तम्। बाध एषः धातुः आत्मनेपदी अस्ति, तस्य बाधति इति रूपं दोषपूर्णम् एव। धन्यवादः। कनिष्ठिका उपमा सन्मानेन अधिष्ठिता कल्पना सौन्दर्येण अनामिका नामवती बभूव। ऋतम् इति तस्य खण्डकाव्ये अतिरम्य कल्पना विलासः दृश्यते। विधानपुष्टार्थं केचन श्लोकान् प्रस्तुतिं करोमि। कश्चित् कान्ता विरहगुणा स्वाधिकारात् प्रमत्ता शापेनास्तं गमित महिमा वर्षभोग्येण भर्तुः। जनकतनया स्नानपुण्योदकेषु रामगिर्याश्रमेषु वसतिं चक्रे यक्षः। आषाढस्य प्रथम दिवसे प्रेक्षणीयं मेघमाश्लिष्टसानुं ददर्श। विरहार्तः सः यक्षः मेघं दृष्ट्वा तं दूतरूपेण अलकानगरीं प्रेषयितुम् उद्युक्तः। असो अनाघ्रता कल्पना कविं कथं स्फुरत्। विस्मयकारकः खलु। न पश्यति रविः तत् पश्यति कविः। रामगिरितः अलकानगरी पर्यन्तं कालिदासेन विरचितं प्रवासवर्णनम् अतीव रोचकं, निसर्ग सौन्दर्य परिपूर्णम्, अम्लानं चित्ररूपमिव दृश्यते। शिष्टाचार प्रवीणा सः यक्षः प्रत्यग्रही कुटजकुसुमैः कल्पिताधार्य तस्मै मेघाय प्रीतिप्रमुख वचनैः स्वागतं व्याजहार। तत्पश्चात् अतीव कुतूहलेन विनयेन तं कामरूपं करुणाद्रं मेघं यक्षः अगदत्। मार्गं तावत् शृणु कथयतः त्वत्प्रयाणानुरूपं सन्देशं मे तदनु जलस्य श्रोस्यसि श्रोत्रपेयम्। खिन्न खिन्न शिखरिषु पदं न्यस्य सन्तासि यत्र क्षीण क्षीण परिलघुपय स्रोतसां चोपभुज्य। प्रियमेघ दूतरूपेण अलकानगरीं सम्प्राप्य कृपया तव दुःखितां भातृजायां मम कुशलं कथय। बन्धो संतप्तानां त्वमसि शरणं, निःशब्दोऽसि प्रादिशसि जलं याचितं याचकेभ्यः। जातं मया यांच्या मोघा वरमधिकुणे नादमे लब्धकामा। अलकानगरीं सम्प्राप्तः त्वम् असि अस्मदीयम् आवासं कथं जानीतः। यक्षः सः स्वयमेव शङ्कते।
स्वयमेव निरसते. तत्रारं धनपती गृहात उत्तरेण प्रपश्य दूरात लक्ष्यं सुरपतीच्या चारुणा तोरणेन यस्योपान्ते कृतकतनया कांतया वर्धितो मे हस्तप्राप्यस्तबकनमितो बालमन्दार वृक्षः. वापी चास्मिन् मरकतशिला बद्ध सोपान मार्गा हेमैश्चन्ना विकचकमलै स्निग्ध वैदुर्यनालये यस्यास्तोये कृतकवसतो मानसं सन्निकृष्टं नाध्यास्यन्ति व्यपतगमशुचा त्वामपि प्रेक्ष्यहंसाः. निःशब्दा खलु महाकवेः कल्पनासौन्दर्यं पदलालित्यं शब्दालङ्कारः रसप्रधानं रचनासौष्ठवं वर्णयितुम् अहम् असमर्था. अतः अन्ते कवेः शब्दानुपयुज्य भावाञ्जलिम् अर्पयामि. एतत् कृत्वा प्रियमुचित प्रार्थनावर्तितो मे रुचिरं काव्यं मेघदूतं कालिदासस्य भूषणम् आनन्देन वारं अनुभवन्तु. धन्यवादः. बहु अग्रे गीता कुलकर्णी भगिनी एकां कथां श्रावयति. कालिदासदिनस्य शुभाशयाः. आषाढमासस्य प्रथमं दिनं कालिदासदिनम् इति सर्वत्र आचर्यते. अनाथः कालिदासः मूढः आसीत्. कालिदास किन्तु सः कालीमातायाः परमः भक्तः आसीत्. ध्वनि आगच्छति कुत्रापि. आषाढमासस्य प्रथमं दिनं कालिदासदिनम् इति सर्वत्र आचर्यते. अनाथः कालिदासः मूढः आसीत्. किन्तु सः कालीमातायाः परमः भक्तः आसीत्. विद्योत्तमा नाम्ना मेधावी राजकन्या शास्त्रार्थे अनेकान् पंडितान् पराजितान् कृतवती. तया अवमानिताः विद्वांसः छलेन तस्याः विवाहं मूढकालिदासेन सह कारयन्ति स्म. यदा विद्योत्तमा एतद् विषयं जानाति तदा सा कालिदासं गृहात् बहिः निष्कासयति स्म. कालिदासः कालीमातां शरणम् अगच्छत्. अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः इति भगवान् भगवद्गीतायाम् उक्तवान्. सकलविद्यापारङ्गतः अभवत्. खण्डकाव्यान् महाकाव्यान् नाटकान् च रचयित्वा सः महाकवि कालिदासः इति प्रख्यातः अभवत्. कविरत्नकालिदासः इति पुरस्कारं राज्ञा प्राप्तवान्. राजा भोजस्य आस्थाने राजकविः इति सन्मानमपि प्राप्तवान्. गच्छता कालेन कालिदासस्य मनसि अहङ्कारस्य उत्पत्तिः अभवत्. विद्या विनयेन शोभते इति उक्तिं तौ द्वौ विस्मृतवन्तौ. एकदा भोजराजा तथा कालिदासः भ्रमणं कर्तुं राज्यात् बहिः गतवन्तौ. बहु दूरं गत्वा तौ मार्गभ्रष्टौ आस्ताम्. क्षुत्पिपासया पीडितौ अभवताम्. किं करणीयम् इति चिन्तितवन्तौ. तत्र एकं कुटीरं दृष्टवन्तौ. कुटीरे एका वृद्धा न्यवसत्. बुभुक्षिताभ्यां खादितुं मधुराणि फलानि पातुं शुद्धं जलं च सा वृद्धा दत्तवती. किञ्चित् कालानन्तरं सा पृच्छति, भवन्तौ कौ, कृपया स्वपरिचयं यच्छताम् इति. आवां राजानौ स्तः इति तौ वदतः. वृद्धा वदति, न, मेघराजः यमराजः इति द्वौ एव राजानौ स्तः. मेघराजः वर्षां कृत्वा सकलां प्राणिनां कृते जीवनदाता भवति. यमराजा तु तेषां प्राणहर्ता भवति. किन्तु भवन्तौ कौ इति सा पृष्टवती. सम्भ्रमितौ तौ आवां धनिकौ इति उक्तवन्तौ. असत्यं, समुद्रः पर्वतः इति द्वौ प्राकृतिक धनसम्पन्नौ स्तः. अतः भवन्तौ कौ इति सत्यं वदताम्. आवाम् अतिथि इति तौ वदतः. न शक्यं, यौवनं धनम् इति द्वौ अतिथि. कदा आगच्छतः कदा निर्गच्छतः इति कोऽपि न जानाति. परन्तु भवन्तौ कौ? आवां यात्रिकौ तौ वदतः. वृद्धा वदति, न,
युवां यात्रिकौ न जगति सूर्यचन्द्रौ यात्रिकौ तयोः अहोरात्रं यात्रा प्रचलति तौ विश्रान्तिम् एव न कुरुतः अतः सत्यं वदतां भवन्तौ कौ इति त्रस्तौ तौ उक्तवन्तौ आवां सहनशीलवन्तौ इति न पृथ्वी तथा माता एते द्वे सहनशीलवत्यौ ते द्वे सर्वं सहेते इति वृद्धा पुनः वदति। इदानीं भोजराजा तथा कालिदासः लज्जितौ अभवताम्। क्षम्यतां मातः, अहङ्कारेण आवाम् उन्मत्तौ आस्ताम्। भवत्याः वचनेन आवयोः अहङ्कारः नष्टः अभवत्। आवयोः स्मृतिः लब्धा। पुनश्च क्षमस्व इति तां शरणं गतवन्तौ। वृद्धायाः रूपेण स्थिता माता सरस्वती प्रत्यक्षा अभवत्। युवयोः अहङ्कारस्य नाशनार्थम् एव अहं योगमायया प्रकटिता अस्मि इत्युक्त्वा ताभ्याम् आशीर्वादं दत्तवती। अहङ्कारं बलं दर्पम् इत्यादीन् तमोगुणान् प्राप्तान् नरान् भगवान् आसुरीषु योनिषु क्षिपति इति वयं भगवद्गीतायां पठामः खलु। अतः अहङ्कारः सर्वदा मास्तु। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः। भगिनी धन्यवादः। अग्रे मानसी धर्मे भगिनी एकां कथां श्रावयति। पूर्तिः। भोजराजस्य सभा। राजा भोज एकः संस्कृतप्रेमी राजा। तस्य सभायां बहवः कवयः पण्डिताः च सन्ति। यथा उक्तमस्ति, काव्यशास्त्रविनोदेन कालो गच्छति धीमताम्। तस्य सभायां बहुवारम् अतीव रञ्जकं सम्भाषणचित् श्लोकस्य एकं चरणं कथितवान्। ठं ठठं ठठठं ठं ठं ठठ ठं ठठ ठं ठठः। सभाम् आवाहनं कृतवान्, कः शीघ्रः समस्यापूर्तिं करोति इति। सर्वे पण्डिताः भ्रान्तमतयः अभवन्। समस्यापूर्तिः। तस्यां सभायां कालिदासः अपि आसीत्। किञ्चित् हसित्वा सः उक्तवान्, रामाभिषेके जलम् आहरन्त्याः हस्ताच्युतो हेमघटो युवत्याः सोपानमार्गेण करोति शब्दं ठठठं ठठं ठं ठं ठठठं ठं ठं ठठः। समस्यापूर्तिः अर्थः। एका युवती रामस्य अभिषेकस्य कृते जलम् आनेतुं गच्छति। तस्याः हस्ते एकः सुवर्णघटः अस्ति। मार्गे एकः सोपानः अस्ति। सत्वरम् आनेतुम् इच्छन्त्यायाः तस्याः हस्तात् घटः पतति। सोपानमार्गेण अधः गच्छन् घटः ठठं ठठं ठं ठठ ठं ठं ठठः इति ध्वनिं करोति। धन्यवादः। मानसी भगिनी, अग्रे प्रवीण कुलकर्णी महोदयाः उपमा कालिदासस्य विषये प्रस्तुतिं करोति। अहं किञ्चित् स्क्रीन् शेरिङ्ग् कर्तुं। कालिदासाय नमः। उपमा कालिदासस्य इति मम विषयः। वरकविः, कविकुलगुरुः, कविकुलशिरोमणिः, दीपशिखा कालिदासः इति नामभिः प्रसिद्धः महाकवि कालिदासः 14 शतके आसीत् इति केषाञ्चन विदुषाम् अभिप्रायः। कालिदासस्य काव्येषु उज्जयिन्यां वर्णनम् अधिकं दृश्यते इति कारणतः तस्य जन्मस्थलं कालिदासेन रचितं बहुप्रसिद्धं रघुवंशम् इति एकं महाकाव्यम्। तत्र 19 सर्गेषु दिलीप नृपतः 21 अग्निवर्ण नृपपर्यन्तं रघुवंशस्य कथा वर्तते। तत्र उपमा व्यतिरिक्तः दृष्टान्तः, उत्प्रेक्षा, अतिशयोक्तिः इति अलङ्काराणाम् अपि उदाहरणानि दृश्यन्ते। प्रथम उदाहरणं रघुवंशस्य 6th सर्गस्य 67 श्लोकम्। अस्मात् एव श्लोकात् अयं कविः दीपशिखा कालिदासः इति ख्यातिः गता। प्रकाट इव प्रपेदे विवर्ण भावं सस भूमिपालः
भावार्थः कः? इन्दुमती स्वयंवरा आख्याने अस्मिन् श्लोके इन्दुमत्याः प्रभावः वर्णितः। इन्दुमती हस्ते पुष्पमालां स्वीकृत्य आवलौ तिष्ठतः नृपान् द्रष्टुं स्वयंवरमण्डपे प्रवेशति। तस्याः सौन्दर्यस्य प्रभावात् आकृष्टाः नृपाः सा माम् एव चिनोति इति विचारेण मुदिताः सन्ति। इन्दुमतेः प्रवेशस्य तथा तस्याः सञ्चारणस्य तुलना महाकविः दीपशिखया सह करोति। रात्रिसमये राजमार्गे अग्रे अग्रे गच्छन्ती दीपशिखा राजमार्गस्य गृहाणि क्रमेण प्रकाशयति। यदा अग्रे गच्छति तदा किञ्चित् अहं द्वितीय पृष्ठं शेयर करोमि। यदा दीपशिखा अग्रे गच्छति तदा अनुक्षणं तमेन अपि तानि गृहाणि आच्छादयति। तथैव दीपशिखा एव सञ्चारिणी इन्दुमती यं यं राजानं त्यक्त्वा अग्रे गच्छति तं तं राजानं विलसतमुखं म्लानं भवति। अस्मिन् श्लोके द्वौ उपमानौ दीपशिखा नरेन्द्रमार्गाट्टः, द्वौ उपमेयौ इन्दुमती तथा भूमिपालस्य मुखम्। द्वितीय उदाहरणम् अस्ति रघुवंशस्य 12 सर्गस्य 3 श्लोकः। सा पौरान् पौरकान्तस्य रामस्याभ्युदय श्रुतिः प्रत्येकं लादयां चक्रे पुल्ये वोद्यानपादपान्। भावार्थः कः? यदा दशरथः श्रीरामस्य अभिषेकं घोषितवान् तदा श्रीरामस्य अभिषेकस्य वार्ता सर्वेभ्यः अयोध्या प्रजाजनेभ्यः सन्तोषं दत्तवती। यथा कृत्रिमा सरित् वा कृत्रिमा जलसिंचन योजना उद्यानवने स्थितान् सर्वान् वृक्षान् जले तोषयति तथैव अस्मिन् श्लोके अपि द्वौ उपमानौ पुल्या उद्यानपादपः तथा द्वौ उपमेयौ अभ्युदयश्रुतिः पौराः च। तृतीय उदाहरणम् अस्ति रघुवंशस्य 12 सर्गस्य 5 श्लोकः। सा किलाश्वासिता चण्डी भर्त्रा तत्संश्रुतौ वरौ उद्ववामेन्द्रसिक्तार्भुर्बीलमग्ना विवो रगौ। भावार्थः यदा कैकेयी रामस्य अभिषेकस्य वार्ता श्रुतवती सा त्वरया दशरथस्य समीपं गच्छति। यथा पर्जन्येन अभिवृष्टाः भूः वल्मीकादौ लीनौ सर्पौ बहिः आगच्छति तथा एव पत्या दशरथेन आश्वासिता परमकोपना सा कैकेयी तेन पूर्वं प्रतिज्ञातं वरद्वयम् अब्रवीत्। अस्मिन् श्लोके अपि द्वौ उपमानौ इन्द्रसिक्ता भूः बिलमग्नौ उरगौ तथा एव द्वौ उपमेयौ अपि भर्त्रा आश्वासिता कैकेयी वत्सश्रुतौ वरौ। महाकवेः कालिदासस्य साहित्य अध्ययनं संस्कृतपण्डिताः एवं कर्तुं शक्नुवन्ति। अस्माभिः सामान्यजनैः तत् बहु कठिनं दृश्यते। यदि मम विवरणे केचित् दोषाः सन्ति तर्हि कृपया क्षम्यतां। धन्यवादः। हरिः ओम्। धन्यवादः। समीचीनम्। अवर्णनीया। इदानीम् अहं श्रावयामि। सरसिजमनुविद्धं शैवलेनापि रम्यं मलिनमपि हिमांशो लक्ष्मीं तनोति इयमधिकं मनोज्ञा वल्कलेनापि तन्वी किमिव हि मधुराणां
मण्डनं नाकृतीनां किमिव हि मधुराणां मण्डनं नाकृतीनाम्। एतत् दुष्यन्तस्य शकुन्तलायाः प्रथमदर्शनम्। भावार्थः अस्ति आश्रमवासिनीं वल्कलधारिणीं शकुन्तलां दृष्ट्वा दुष्यन्तः एतं श्लोकं वदति। यद्यपि कमलं शैवलेन आवृत्तं भवति तर्हि रम्यं भासति, चन्द्रः कलङ्कं धरति तर्हि शोभयति। एषा सुकुमारी बाला केवलं वल्कलं धारयित्वा अपि अतीव सुन्दरा दृश्यते। तात्पर्यमस्ति यः मूलतः सुन्दरः अस्ति तस्य कृते बाह्यमण्डनस्य किं प्रयोजनम्? मराठी भाषां वदामः चेत् जातीच्या सुंदराला सगळंच शोभतं। धन्यवादः। अग्रे प्रज्ञा ठक्कर भगिनी खण्डकाव्य विषये प्रस्तुतिं करोति। अस्माकं संस्कृतसाहित्यम् अतीव विस्तृतम् अस्ति। अत्र अनेकानि बहुमूल्यानि शास्त्राणि यथा वेदाः, वेदाङ्गानि, ब्राह्मणग्रन्थाः, अरण्यग्रन्थाः, उपनिषदः, काव्यानि, नाटकानि, अमरकोशादि ग्रन्थाः रत्नसदृशानि विराजन्ते। तेषु आधुनिकसमाजे काव्यानां प्रति महान् आदरः वर्तते। यतोहि काव्यानि कोमलमति पाठकानां कृते सरलानि, सुबोध्यानि, आनन्दप्रदायकानि च भवन्ति। काव्यस्य प्रकारद्वयम् अस्ति, दृश्यकाव्यं, श्रव्यकाव्यम्। श्रव्यकाव्यस्य पुनः प्रकारत्रयं पद्यं, गद्यं, पद्य उभयात्मकम्। महाकाव्यं, खण्डकाव्यं, काव्यं, कोशकाव्यम् एवं चत्वारः प्रकाराः पद्यकाव्यस्य। तेषु अहं खण्डकाव्यम् इति विषये वक्तुम् इच्छामि। खण्डकाव्यस्य लक्षणानि कथं मेघदूतकाव्ये खण्डकाव्यस्य लक्षणानि समन्वितानि इति विषये वक्तुम् इच्छामि। खण्डकाव्यविषये वदामि चेत् अस्माकं मेघदूतम्, इदानीमेव भगिनी उक्तवती मेघदूतविषये। तर्हि मेघदूतम् इति कालिदासेन विरचितं श्रव्यकाव्यं खण्डकाव्यान्तर्गतं भवति। यतोहि खण्डकाव्यस्य सर्वाणि लक्षणानि अत्र समन्वितानि भवन्ति। एकं लक्षणमस्ति खण्डकाव्यस्य यत् खण्डकाव्यमिति शब्दादेव वयं स्पष्टतया ज्ञातुं शक्नुमः यत् तत्र मानवजीवनस्य एकस्यायाः घटनायाः वर्णनं तत्र उपलभ्यते, न तु सम्पूर्णजीवनस्य। मेघदूतकाव्ये अपि पश्यामश्चेत् तत्र अपि रामगिर्याश्रमे मेघं दृष्ट्वा विरहिणः यक्षस्य अल्कानगर्यां तस्याः स्वप्रेयस्याः समीपे सन्देशप्रेषणम् इति अस्य काव्यस्य मुख्यविषयः वर्तते। अत्र यक्षजीवनेन सह सम्बन्धिताः एकस्यायाः घटनायाः एव उल्लेखः वर्तते, न तु सम्पूर्णजीवनस्य। अतः एकदेशानुसारी इति यद् खण्डकाव्यस्य लक्षणं वर्तते तदत्र समन्वयति। भारतीयसंस्कृत्यां चत्वारः पुरुषार्थाः कल्पिताः: धर्मः, अर्थः, कामः, मोक्षश्च। रुद्रट् इति एकः अस्ति महोदयः अस्ति, तस्य मतानुसारणं कश्चनः एकपुरुषार्थः खण्डकाव्यस्य फलं भवेत्। मेघदूतकाव्ये कामहैत्री इति यत् तृतीयः पुरुषार्थः अस्ति तत् फलितं भवति विरहिणः यक्षस्य मनोऽभिलाषायाः मेघमाध्यमेन अलकापुरी मध्ये निवसत्याः नायिकायाः समीपे प्रेषणं कामनायाः एव प्रतिफलनम् इति वक्तुं शक्नुमः। इतोपि एकं लक्षणं खण्डकाव्यस्य नाम तत्र
असमग्ररूपेण बहवः रसाः भवन्ति, परन्तु समग्ररूपेण एकः रसः भवति। मेघदूतकाव्ये समग्ररूपेण विप्रलम्भ शृङ्गारः वर्तते। असमग्ररूपेण बहवः रसाः तत्र सन्ति, तस्य आस्वादं वयं इदानीं स्वीकृतवन्तः एव, परन्तु समग्ररूपेण शृङ्गारः रसः इति वक्तुं शक्नुमः। पुनः मेघदूतस्य इतोपि लक्षणानि, इतोपि एकं लक्षणं नाम खण्डकाव्यं लघुः भवति महाकाव्यस्य अपेक्षया। महाकाव्य सदृशम् अधिकाः सर्गाः न भवन्ति खण्डकाव्ये। मेघदूतमपि भागद्वये विभाजितः। तत्र आहत्य 100+ श्लोकाः विद्यन्ते। एकेन एव छन्दसा शृङ्गाररसपोषकाः अनेके श्लोकाः तत्र मेघदूतकाव्ये सन्ति। इदं काव्यं गेयमपि भवति। तत्र अधिकनायकनायिकाः नायिकानां समन्वयः नास्ति अस्मिन् काव्ये, अतः स्वरूपेण इदं काव्यं खण्डकाव्यम् इति परिगण्यते। धन्यवादः। बहु उत्तमं विवेचनं प्रज्ञा भगिनी, धन्यवादः। अधुना अहम् अजविलापः इति विषये प्रस्तुतिं करोमि। शृङ्गाररसस्य राजा आसीत्। एतस्य रसस्य अभिव्यक्तिः तस्य काव्ये विशिष्यते। भवभूति कथयति स्म, एको रसो करुणो एव। तस्य काव्ये करुणरसस्य अभिव्यक्तिः अतीव हृद्या। किन्तु कालिदासः महाकवि एव। तस्य काव्ये अपि करुणरसस्य अभिव्यक्तिः हृदयस्पर्शी अस्ति। बहूनि उदाहरणानि सन्ति, किन्तु अद्य केवलम् एकं वदामि। दशरथस्य पिता राजा अजः, इन्दुमतिः तस्य पत्नी। इति कथ्यते यत् इन्दुमतिः अतीव कोमला स्त्री। एकदा राजा अजः राज्ञी इन्दुमती च वनविहारार्थम् अगच्छताम्। तत्समये महर्षि नारदमुनिः आकाशमार्गेण गच्छन् आसीत्। नारदस्य वीणायाः पुष्पमाला वायोः कारणात् आकाशात् पतित्वा इन्दुमतेः हृदये आतिष्ठत्। हा हन्त! सुकुमारी इन्दुमतिः तेन आघातेन तत्क्षणमेव मृतवती। राजा अत्यन्त शोकाकुलः जातः। तां स्वस्य अङ्के स्थापयित्वा सः अवदत्, मनसा अपि न विप्रियं मया कृतपूर्वं तव किं जहासि मां। ननु शब्दपतिः क्षितेरहं त्वयि मे भावनि बन्धनारतिः। मया मनसा अपि तव विप्रियम् अप्रियम् अथवा अरुचिकरं न कृतं, तर्हि केन कारणेन मां त्यजसि? ननु अहं क्षितेः पृथिव्याः शब्दतः एव पतिः, किन्तु मम प्रीतिः त्वयि एव अस्ति। अजस्य शोकः तीव्रः एव। सः अग्रे अपृच्छत्, गृहिणी सचिव सखी मिथः प्रियशिष्या ललिते कलाविधौ करुणाभिमुखेन मृत्युना हरता त्वां वद किं न मेरुतम्। त्वमेव दाराः बुद्धिसहायः मन्त्री नर्मसचिवः मनोहारे कलाप्रयोगे प्रियशिष्यासि। त्वां हरता दयाशून्येन मृत्युना मे किं न ऋतं वद। मम सर्वमपि ऋतम् इति सरलार्थः। अहो कारुण्यपूर्णः अजस्य विलापः। धन्यवादः। अग्रे मनीषा घाटगे भगिनी एकं गीतं गायति। कालिदासो जने जने कंठे कंठे संस्कृतम्। कालिदासो जने जने कंठे कंठे संस्कृतम्।
ग्रामे ग्रामे नगरे नगरे गेहे गेहे संस्कृतं कालिदासो जने जने कंठे कंठे संस्कृतं सरला भाषा मधुरा भाषा दिव्य भाषा संस्कृतं सरला भाषा मधुरा भाषा दिव्य भाषा संस्कृतं मुनिजनवाणी कविजनवाणी प्रियजनवाणी संस्कृतं कालिदासो जने जने कंठे कंठे संस्कृतं कालिदासो जने जने कंठे कंठे संस्कृतं वसतो वसतो रामचरितं प्रियजन भाषा संस्कृतं वसतो वसतो रामचरितं प्रियजन भाषा संस्कृतं स्थाने स्थाने भारत देशे सदने सदने संस्कृतं कालिदासो जने जने कंठे कंठे संस्कृतं कालिदासो जने जने कंठे कंठे संस्कृतं मुनिजनवांछा कविजनवांछा प्रियजनवांछा संस्कृतं मुनिजनवांछा कविजनवांछा प्रियजनवांछा संस्कृतं वदने वदने कार्यक्षेत्रे वार्तालापे संस्कृतं कालिदासो जने जने कंठे कंठे संस्कृतं कालिदासो जने जने कंठे कंठे संस्कृतं ग्रामे ग्रामे नगरे नगरे गेहे गेहे संस्कृतं कालिदासो जने जने कंठे कंठे संस्कृतं कालिदासो जने जने कंठे कंठे संस्कृतं धन्यवादः धन्यवादः बहु सुमधुरं मनीषा भगिनी। वयं भाग्यवन्तः यत् कार्यक्रमस्य अतिथिपदं मान्या प्राध्यापिका सोमन् भगिनी स्वीकृतवती। तस्याः परिचयम् अहं समयस्य अभावात् संक्षेपेण एव करिष्यामि। मेधा भगिनी मराठी भाषायां तथा राज्यशास्त्र विषये MA पदवीं प्राप्तवती। सा MPhil BEd अपि अस्ति। संस्कृत भाषा विषये तस्याः विशेष रुचिः अस्ति। सा छात्रान् संस्कृत भाषा विषये मार्गदर्शनं करोति। तस्याः लेखनं बहु विविधतापूर्णम् अस्ति। संस्कृत वाङ्मय दर्शन, सावरकर वाङ्मय दर्शन, राम गणेश गडकरी वाङ्मय दर्शन, नवरात्र उत्सव, सामाजिक वैज्ञानिक सांस्कृतिक महत्व, प्राचीन स्त्रिया इत्यादयः तस्याः केचन लेखन विषयाः। सुमधुर संस्कृत सुभाषिते भाग 1 आणि 2 मराठी आणि इंग्रजी अर्थासहित सार्थ 12 संस्कृत स्तोत्राणी मराठी आणि इंग्रजी भावार्थासहित एतानि तस्याः लोकप्रियाणि पुस्तकानि। सा एका प्रख्याता वक्त्री अस्ति। भगवद्गीतायाः 18 अध्यायानां विवरणम् इति तस्याः एक प्रियः व्याख्यानविषयः। मेघदूत, अभिज्ञान शाकुंतल, कौरव कुलातील स्त्रिया आणि सद्यस्थिती, श्रीकृष्ण एक युगपुरुष, विविध प्राचीन ऋषी, पसायदान, समर्थांचा संदेश, भारतीय सण उत्सव इत्यादयः तस्याः लेखन विषयाः। सा नियमितरूपेण वृत्तपत्र लेखनं करोति। इदानीं प्रगतवर्षतः संस्कृत साहित्य परिचयः इति विषये तस्याः लेखानां प्रकाशनं सागर वृत्तपत्रे प्रचलन् अस्ति। मेधा भगिनी मनपूर्वक धन्यवादाः। श्रोतृवर्गस्य कृते केचन बोधपूर्णाः शब्दाः भवेयुः इति प्रार्थये। ऑडियो ऑन करा मेधा। नमो नमः। अद्य आषाढ़ शुद्ध प्रतिपदा दिने आदरणीयः कविकुलगुरु कालिदास महोदयाय सविनयं वन्दनम्। शिरीष महोदया मां कार्यक्रमस्य कृते आमन्त्रवती, अतः अहं प्रथमं धन्यवादं ददामि। प्रारम्भे हि सर्व संस्कृत भारती सदस्यां प्रति सहर्षेण
अभिनन्दनं करोमि। संस्कृतभाषा देववाणी अतिप्राचीना अस्ति। नैकाः साहित्यिकाः अनेकविषयेषु लेखनं कृत्वा संस्कृतभाषाम् अलङ्कृतवन्तः। कालिदासमहोदयस्य वाङ्मयं पठित्वा चिन्तनं कृत्वा विविधकलाविष्कारैः भवन्तः सर्वे सादरीकरणं कृतवन्तः च आनन्दिताः अभवन्। अहमपि भवताम् अनेककथाः, गीतानि, सुभाषितानि इत्यादयः कलाविष्कारान् श्रुत्वा अतीव सन्तुष्टा अभवम्। अतः युष्मान् सर्वान् अभिनन्दयामि। अहं भवद्भ्यः शुभेच्छां ददामि। यशोवन्तः भवन्तु, विजयिनः भवन्तु, सदा सर्वकाले विजयन्तु। जयतु संस्कृतं, जयतु महाकवि कालिदासः, जयतु संस्कृतभाषा। धन्यवादः। धन्यवादः। बहु उत्तमं भाषणम्। अग्रे अत्र धन्यवादः मेधा भगिनी। अत्र संस्कृत भारती कोकण प्रान्ततः विद्वत् परिषत् प्रमुखा महाबलभट्ट महोदया उपस्थिता अस्ति। अहं तं प्रार्थये सः अस्मान् बोधयति वा? एकनिमेषं शिरीष भगिनी, प्रथमं परिचयं कारयामि महोदयस्य। आमाम्। अस्तु। अत्र मान्यः महाबल भट्ट महोदयः मूलतः कर्णाटकतः अस्ति। गोवा पर्वरी मध्ये महोदयस्य निवासः अस्ति। माप्सा सेंट जेवियर महाविद्यालये महोदयः संस्कृतं पाठयति। शिक्षकरूपेण, प्राध्यापकरूपेण तत्र तस्य कार्यमस्ति। संस्कृत भारत्याः कोङ्कण प्रान्तस्य विद्वत् परिषत् प्रमुख इति महोदयस्य इदानीं दायित्वमस्ति। महोदय बहुभ्यः वर्षेभ्यः संस्कृतस्य कृते संस्कृत भारत्यां कार्यं कुर्वन् अस्ति। महोदयस्य स्वागतं। महोदय कृपया अस्मान् स्वशब्दैः बोधयतु। सर्वेभ्यः नमो नमः। अद्यतन कार्यक्रमस्य मुख्यातिथिवर्ये मेधा भगिनी, तथैव कार्यक्रमस्य सञ्चालके शिरीष भगिनी, ठाणे जनपदस्य मन्त्रिणी दीप्ति भगिनी, तथैव अन्येपि संस्कृत अनुरागिणः, कालिदासस्य अनुचराः इति वयं वदामः। तस्य काव्यस्य, तस्य वचनस्य च अनुसरणं वयं जीवने कुर्वन्तः एव स्मः। तादृशाः भवन्तः सर्वे अत्र उपस्थिताः सन्ति। भवतां सर्वेषाम् अभिनन्दनम्। कार्यक्रमः तु बहु सुन्दरः अस्ति। भवतां स्वयं स्वेच्छया भवन्तः एतत् सर्वं कृतवन्तः, स्वयं चिन्तयित्वा। शिरीष भगिनी तु प्रतिभा सम्पन्ना अस्ति। तस्याः पूर्वमपि एवं कार्यक्रमसंयोजनं बहु सम्यक् कृतवती अस्माकं गीताकेन्द्रे अपि। मम गीताकेन्द्रस्य छात्रा वर्तते सा। तथैव अनेके छात्राः अत्र दृश्यन्ते अपि। बहु सन्तोषस्य विषयः। सा विद्वत्परिषदः दायित्वं जनपदस्तरे स्वीकृत्य उत्तमतया आरम्भं कृतवती। तदर्थं तस्याः अभिनन्दनं। तस्याः कृते प्रोत्साहनं ददाति दीप्ति भगिनी अपि। सा अपि कार्यचतुरा अस्ति। अतः तस्याः सहयोगेन एषः कार्यक्रमः सम्यक् निरूढः इति अहं चिन्तयामि। भवतां सर्वेषामपि प्रस्तुतिः सुन्दरी आसीत्, श्लाघनीया अपि। अस्माकं विद्वत् परिषदः एवम् उद्देश्यमस्ति। एकं तु विदुषां सङ्घटनं,
इदानीं मेधा भगिनी अपि विदुषी अस्ति, तस्याः किञ्चित् योजनम् अभवत्। वस्तुतः शिरीष भगिनी मामेव उक्तवती आसीत् भवान् एव आगच्छतु भाषणं कर्तुमिति, परन्तु तत्रस्थमेव कमपि विद्वांसं तत्र योजयतु, अहमपि आगच्छामि इति उक्तवान् आसम्। तेन कारणेन अस्माकं कार्येण सह विदुषामपि सहयोगः भवतु। संस्कृतभारती केवलं सम्भाषणसंस्कृतमेव न पाठयति, विद्वत्तायाः अपि पोषणं करोति, विदुषां संस्कृतमपि प्रसारयति इति अस्माकं ध्येयमस्ति। तदर्थमेव विद्वत् परिषद् इति प्रकल्पः अत्र कृतः अस्ति। अखिलभारतीयस्तरे तत्र मनोरमा पुरस्कारः दीयते, भवतां शलाका परीक्षा इति भवति, भवतां ज्ञानं स्यात् तद्विषये। तादृशमपि संस्कृतभारती करोति। अतः विद्वज्जनाः अपि अस्माभिः सह योजिताः भवन्तु इति उद्देशेन वयं विद्वत्परिषदः आरम्भं कृतवन्तः। तस्य सार्थक्यम् इति अहं चिन्तयामि। एवं भवन्तः एतादृशं कार्यक्रमं कृतवन्तः। एवमेव जनपदे काव्यवर्गः, व्याकरणवर्गः, शास्त्रपरिचयवर्गः एवं सर्वं भवतु। तेन विदुषामपि सन्तोषः भवति। एव अस्मादृशाः सामान्यजनाः स्मः, वयमपि किञ्चित् तस्य आनन्दं विदुषां ज्ञानं च प्राप्तुं शक्नुमः इति अहं चिन्तयामि। अहं तु विद्वत्परिषदः प्रमुखः इति नास्मि, विद्वज्जनसेवकः अस्मि। केवलं संयोजनं मम दायित्वम् अस्ति। अतः यदा यदा विद्वज्जनानां सम्पर्कः भवति तद् मम भाग्यम् इति अहं चिन्तयामि। अतः एवमेव कार्यक्रमः अग्रेपि भवतु। प्रान्तपक्षतः अपि अस्माकं सम्पूर्णसहकार्यम् अस्ति एव। किमपि साहाय्यम् अस्ति चेत् वयं सदा सर्वदा स्मः इति उक्त्वा अहं विरमामि। मेधा भगिनी पुनश्च विद्वत्परिषदः परतया अहं धन्यवादान् समर्पयामि। बहु सम्यक् मार्गदर्शनं सा कृतवती। धन्यवादाः। धन्यवादः महाबलमहोदय। यथा नरेन्द्र मोदी महोदय वदति प्रधानसेवकः, तथैव विद्वत् परिषत् सेवकः इति महोदय अवदत्। बहु चतुरः अस्ति मेधा महोदय। भवत्याः कार्यबाहुल्यात् समयं निष्कास्य अस्माकं कार्यक्रमे भवती आगतवती, अतः अहं धन्यवादान् व्याहरामि। महाबलं महोदय नहीं, बहु उत्तमं। भवती आगे बहु व्यस्ता अस्ति भवती। अद्य एव अहं चिन्तयामि द्वितीया अथवा तृतीया सभा अस्ति न भवत्याः कृते। महाबल भट्ट महोदय अपि बहु व्यस्तः अस्ति, तर्हि अपि सः आगतवान्, अस्माकं बोधितवान्। अहं तमपि धन्यवादान् व्याहरामि। अत्र उपस्थिताः मान्यवराः, तेषामपि धन्यवादाः। दीप्ति भगिन्याः मार्गदर्शनं महत्त्वपूर्णमेव आसीत्, तस्याः अपि धन्यवादाः। भवन्तः सर्वे अपि संस्कृत अनुरागिणः अत्र आगत्य कार्यक्रमम् अलङ्कृतवन्तः। भवतां सर्वेषामपि भूरिशः धन्यवादाः। अन्ये संस्कृतप्रेमिभिः सद्यस्कमाध्यमेन अद्य अत्र नैकाः उत्तमाः प्रस्तुतयः कृताः। सिद्धतां कृते बहु न्यूनः समयः आसीत्। तेषां प्रयत्नः श्लाघनीयः। तेषाम् अभिनन्दनं, धन्यवादाः च। कार्यक्रमस्य समाप्तिः शान्तिमन्त्रेण भविष्यति। रेणुका शानभाग महोदया तस्य प्रस्तुति शान्तिमन्त्रं वदति। भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति।